ओम श्री परमात्मने नमः। अद ज्ञान विज्ञान योगो नाम सप्तमोऽध्यायः। श्री भगवानुवाच मय्या सप्तमनापात योगं युज्यं मदाश्रयः असंशयं समग्रं मां यदा ज्ञास्यसि दर्शनो ज्ञानं तेजं च विज्ञानमिदं वक्ष्यामि शेषतः यज्ञात्वा नेह भूयो अन्यत् यातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यदति सिद्धये यदतामभिषिक्तानां कश्चिन्मां वेदि तत्त्वतः भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरस्तता अपरेयमिदर्शन्यां प्रकृतिं विद्धि मे परां जीवभूता महाबाहो येदन्ताय ये जगत् एतद्योनीनि भूतानि सर्वाणि प्युपतारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्य च मत्तः परतरं ज्ञायते किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोत्रं सूत्रे मणिगणा इव रसोगमस्तु कौन्तेय प्रभास्मे शशि सूर्ययोः प्रणवः सर्ववेदेषु सत्यके पौरुषमृषो पुण्यो गन्धपृथिव्यां च तेजस्यास्मि विभालसौ जीवनं सर्वभूतेषु तपस्यास्मि तपस्विषो बीजमां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धे बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां साहं कामरागविवर्जितं धर्मावृद्धो भूतेषु कामोऽस्मि परदर्शक एषैव सात्विका भावा राजसासामशाश्रये मत्त एवैदितान् विद्धि नर्तकं तेषु ते मयि त्रिभे गुणमयैर्भावैः रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् तैर्विशेषा गुणमये मम माया दुर्गतया मामेव ये प्रपद्यन्ते मायामेतां दहन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः मायया अपकृतज्ञानामासुरं पावमाश्रिताः चतुर्विधा भजन्ते मां जना सुकृतिनो अर्जुन आत्तो जिज्ञासुरत्तादि ज्ञानी च परदर्शभ तेषां ज्ञानी नित्ययुक्त एकपत्तिर्विशिष्यते प्रियो हीनानिनो अत्यकमच मम प्रियः उदारा सर्व एवैते ज्ञानी तात्वैव मे मतम् आसीदस्तरियुक्तात्मा मामेननुत्तमां गतिं बहुनां जन्ममामन्ते ज्ञानवान् प्रपद्यते वासुदेव सर्वमिति समगात्मा सुदुर्लभ कामस्तस्य कृतज्ञानाः प्रपद्यन्ते अन्यदेवताः तं नियतमार्षाय प्रकृत्या नियतास्वया यो यां तनुं भक्तः शक्तया चितुमिच्छति तस्य चलां सश्रां तामेव विदितान्यहान् शक्तया युक्तः सस्याराधनमीगते लभते साधकानैव नामेव विदितान्यहान् अन्धवस्तो बलं तेषां तद्भवद्बल्गदेदशां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामर्दि अव्यक्तं व्यक्तिमापन्नं मन्यते मामयुक्तयः परं पावमजानन्तो मामयमनुमुत्तमम् नागं मृगाच सर्वस्य योगमाया समागतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समधीयानि वर्तमानाति सार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन ईर्ष्यातो वेद मुक्तेन द्वन्द्वमोहेह भारत सर्वभूतानि सम्मोहं सर्गो यान्ति परन्तप येषां द्वन्द्वमलं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दुरत्वतः जरामरणमोक्षाय मातृमेश्वरयन्ति ये ते ब्रह्मनिर्विकृत्य दद्यातं सर्वसाखिलं स्वादिभूतानि दैवन्य
प्रयाणकाले अपि च मां विदो युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञान